रहस्यत्रयम्। अथ प्राथानिकं रहस्यम्। ॐ अस्य श्री सप्तशतीरहस्यत्रयस्य ब्रह्मविष्णुरुद्राऋषयः महाकाली महालक्ष्मी महासरस्वत्यो देवताः अनुष्टुप् छन्दः नवदुर्गा महालक्ष्मीर्बीजम्। श्रीं शक्तिः ममाभीष्टफलसिद्धये सप्तशतीपाठान्ते जपे विनियोगः। ॐ राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानां वक्तुमर्हसि आराध्यं यन्मया देव्या स्वरूपं येन वै द्विजा विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिरुवाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवावाच्यन्नराधिपा सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्संव्यवस्थिता मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रति नागल्लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि तप्तकाञ्चन वर्णाभा तप्तकाञ्चन भूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमपरं तमसा केवलेन हि सा भिन्नाञ्जनसङ्काशा दंश्राञ्चितवरानना विशाललोचना नारी बभूव तनुमध्यमा खड्गपात्रशिरः खेटैरलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजम् तां प्रवाचा महालक्ष्मीस्तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी क्षुधातृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधिते सोऽश्नुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृपा सत्वाख्येनातिशुद्धेन गुणेनन्दुप्रबन्धधौ अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी सा बभूव वरा नारी सामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेगगर्भा सुरेश्वरी अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं युवाञ्जनयुतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन् विधे विरञ्चेति धातरित्याह तन्नरं श्रीः पद्मे कमले लक्ष्मीत्याह माता स्त्रियं च ताम् महाकाली भारती च मिथुने सृजतः सह एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकालीं सितां स्त्रियं सरुद्रशङ्करस्थाणः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः सा स्त्री भाषा स्वराक्षरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शुभा ये वै युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीर्वरदां वासुदेवाय च श्रियम् स्वरया सह सम्भूया विरञ्चोण्डमजीजनत् बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादिकार्यजातमभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पपोषपालयामास तल्लक्ष्मा सह केशवः महालक्ष्मीरेवमजा राजन् सर्वेश्वरेश्वरी निराकारा च साकारा सैव नानाभिधानभृत्
नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् स्वस्ति श्रीमार्कण्डेयपुराणे प्राधानिकं रहस्यं श्रीजगदम्बार्पणमस्तु।